गणेश पुराणम उपासना खंड अष्टादशाध्याय महाविष्णुना गणेशाय दर्शनम वर प्रधानंच सिद्धक्षेत्रस्योत्पत्तिः। सोमकांत उवाच कथम जजाप हरिः कुत्र वा मंत्रमुत्तमम् सिद्धिं च वापस कथम वदने तत्सविस्तरम्। भृगुरुवाच सिद्धिक्षेत्रमिति ख्यातं भुवि सिद्धिकरं परं तत्र गत्वा महाविष्णोस्तताप परमं तपः ध्यायन् विनायकं देवं षडक्षरविधानतः आराधयामास तदा जित्वा काणि प्रयत्नतः। बाणास्त्रेण तो कृत्वैव पूर्वं दिग्बन्धमादृतः भूतशुद्धिं विधायैव प्राणानां स्थापनं तथा कृत्वान्तर्मातृकान्यासं आधारादिक्रामेण तु बहिश्च मातृकान्यासं मस्तकादिक्रामेण च प्राणानायम्य मूलेन ध्यात्वा देवं गजाननम् आवाहनादिमुद्राभिः पूजयित्वा मनोमयैः द्रव्यैर्नानाविधैश्चैव षोडशैश्चोपचारकैः जजाप परमं मन्त्रं विष्णोर्योगेश्वरेश्वरः। गते वर्षशते काले परमात्मा गणाधिपः प्रत्यक्षतां ययौ तस्य कोटिसूर्याग्निसन्निभः अतिप्रसन्नहृदयो बभाषे गरुडध्वजं याचस्व त्वं वरान्मत्तो यांस्त्वं कामयसे हरे ददामि तानहं सर्वांस्तपसानेन तोषितः पूर्वमेवार्चितस्यां चेत् विजयस्ते ध्रुवं भवेत्। हरिरुवाच ब्रह्मेशानामिन्द्रमुख्याश्च देवा यं त्वां द्रष्टुं नैव शक्तास्तपोभिः तं त्वां नानारूपमेकस्करूपं पश्ये व्यक्ताव्यक्तरूपं गणेशं त्वं योऽणुभ्योऽणुस्वरूपो महद्भ्यो व्योमादिभ्यस्त्वं महान् सत्त्वरूपः सृष्टिं चान्तं पालनं त्वं करोषि वारं वारं प्राणिनां दैवयोगात् सर्वस्यात्मा सर्वगं सर्वशक्तिः सर्वव्यापी सर्वकर्ता परेशः सर्वद्रष्टा संहारकर्ता पाता धाता विश्वनेता पितापि एतादृशस्य ते देव दर्शनान् मम सिद्धयः सम्भविष्यन्ति सर्वत्र तथाप्येकं वदामि ते ममैव योगनिद्रान्ते श्रुतिर्मलसमुद्भवो मधुकैटभौ महासत्त्वौ कंखाधितो मोद्यत ताभ्यामहं ततो युद्धं कृतवान् बहुवत्सरम्। ततक्षीण बलं स्वाहं शरणं समुपागतः अथो यथा तयोर्मत्तो वधस्यात्तद्विचार्यता अन्येषामपि दैत्यानां जयेन यश उत्तमं देहि मे परमेशान भक्तिं ते ह्यन पायिनी।
यया मे कीर्तिरतुलां त्रैलोक्यं पावयिष्यति। गणेश उवाच यद्यत्ते प्रार्थितं विष्णो तत्तत्ते भवीत ध्रुवं यशोबलं पराकीर्तेरभिघ्नश्च भनिष्यति। मुनीरुवाच एवमुक्त्वा महाविष्णुं तत्रैवान्तर्दधे विभुः। तत आनन्दपूर्णोऽसौ मिनीतावसुरोजिता प्रासादं निर्ममे तत्र स्फटिकं भूरिरत्नकं लसत्काञ्चनशिखरं चतुष्द्वारं सुशोभनं प्रतिमां स्थापयामास गण्डकीयोपालैकृता। देवाश्च मुनयसिद्धिर्विनायक इति प्रथा चक्रुरत्र यत सिद्धिः प्राप्तेयं हरिणा शुभा। सिद्धक्षेत्रं ततस्तत्तो पप्रथे भुवि सर्वशः तत जगामस हरिर्यत्र तो मधुकैटभो। दृष्ट्वा तौ हरिमायान्तं जह सतुर्निनिन्दतुः भिघक्ष्यामं मुखं तेद्य दर्शितं तौ कुतः पुनः। आवां तु ते महामुक्तिं दास्यवोत पुनः किल लघुतां च प्रयातोऽसि किमर्थं रणमागतः। हरिर्वाच सहसा दहते सर्वं लघुरेव हुताशनः। लघुदीपो महद्रात्रौ यथा संहरते तमः तथा वामाहमद्यैव शक्तो नाशाय दुर्मदौ। मुनिर्वाच इति तस्येव च श्रुत्वा तिक्रुद्धो मधुकैटभो। सहसा जग्नतुर्विष्णुं मुष्टिभ्यां हृदये भृशं ततः पुनर्मल्लयुद्धं तयोस्तस्य व्यवर्धत। युद्ध्वा बहुदिनं ताभ्यां वरं दातुं सुमुत्सुकः उवाच श्लक्ष्णया वाचा हरिस्तौ मधुकैटभो। मम प्राहार्हान् हि युवां सहर्त बहुला समाः युवयो पुरुषार्थेन प्रीतोऽहं दैत्य पुङ्गवा। युवयो सदृशौ नैव सम्भूतौ न भविष्यतः। तावूचतुः अस्मत्तस्त्वं वरान् ब्रूहि दास्यावस्तान् हरे बहून् आवां हि तव युद्धेन सन्तुष्टौ च भृशं त्वयि। मुनिर्वाच तयोर्वचनमाकर्ण्य मया मोहितयोर्हरिः। श्रुत्वा बभाण शैत्यो मे वरान् दातुं समुद्यतां तदा मे वध्यतां ज्ञातं पर एष वृतो मया। तदा सर्वं जलमयं दृष्ट्वा तौ मधुकैटभो उचतो परमप्रीतौ तव हस्तान्मृतिशुभ। अन्ते त्वचिन्तनात् सद्यो मुक्तिं यान्ति सनातनी। यत्र नोर्वी जलमयी तत्र नो जहि माधव। सर्वं त्यजावो नो सत्यं सत्ये सर्वं प्रतिष्ठितम्। मुनिर्वाच तयोरित्थं वच श्रुत्वा जघनेतो दधारः चक्रेण क्षुरधारेण चिच्छेद शिरसीतयोः। ततो देवा मुमुदिरे ववर्षो कुसुमाणि च। गन्धर्वा नण्डृत्तुः सर्वे जगोरप्सरसां गणाः। ततस्तु विष्णोरभ्येत्य ब्रह्माणं परमिष्टिनं। कथयामास वृत्तात्तं सर्वं हर्ष विनिर्भरः।
हरिर्वाच यदा शक्तो विजेतुं तौ तदाहं गिरीशं गतः शंकरेणोपदिष्टोऽहं षडर्णमन्त्रमुत्तमम् आराधयम् अहं तेन देवं विघ्नेश्वरं विभुं तेन दत्तावरामहं नानाकामफलप्रदाः तत्प्रभावान् मया दुष्टो निहतो मधुकैटभो स्तुतसम्पूजितस्सोत तदैवान्तर्दधे विभुः विज्ञातो महिमा तस्य गणेशस्य महात्मनः शंकरस्य प्रसादेन हनिष्ये दैत्ये दानवान् देवाश्च मुनयः सर्वे स्तुत्वा देवं गजाननम् ब्रह्माणं शंकरं मां च ययुस्वं स्वं निकेतनम् य इदं शृणुयान्नित्यं महात्म्यं पापनाशनम् कस्मादपि भयं न स्याल्लभते सार्वकामिकम् कस्मादपि भयं न स्याल्लभते सार्वकामिकम् इति श्रीगणेशपुराणे उपासनाखण्डे सिद्धक्षेत्रोत्पत्तिकथनं नामाष्टादशोऽध्यायः।